श्रीमद् वाल्मीकि रामायणम् अयोध्याकाण्डम् पञ्चदशः सर्गः। रामानयनायान्तःपुरान् निर्गच्छन् सुमन्त्रो राजागमनम् प्रतीक्षमानान् वसिष्ठादीन् गृहीतोपायनाश्च महीपतीन् द्वार्यवलोक्य राज्ञे तदागमनम् न्यवेदयत्। तेन प्रतिप्रेरितश्च राममानेतुम् तदन्तःपुरम् प्रविवेश। ते तु ताम् रजनीमुष्य ब्राह्मणा वेदपारगाः उपतस्थुरुपस्थानम् सह राजपुरोहिताः अमात्या बलमुख्याश्च मुख्याये निगमस्य च राघवस्याभिषेकार्थे प्रीयमानाः सुसङ्गताः। उदिते विमले सूर्ये पुष्ये चाभ्यागते घनी लग्ने कर्कटके प्राप्ते जन्म रामस्य स्थिते अभिषेकाय रामस्य द्विजेन्द्रैरुपकल्पितम् काञ्चना जलकुम्भाश्च भद्रपीठम् स्वलङ्कृतम् रतश्च रम्यगास्थीर्णो भास्वता व्याघ्रचर्मणा गङ्गायमुनयोः पुण्यात् सङ्गमादाहृतं जलं याश्चान्या सरितः पुष्प पुण्या ह्रदः कूपा सरांसि च प्राग्वहाश्चोर्ध्ववाहाश्च तिर्यग्वाहाश्च क्षीरिणः ताभ्यश्चैवाहृतं तोयं समुद्रेभ्यश्च सर्वशः क्षौद्रं दधि घृतं लाजा दर्भासुमनसः पयः अष्टौ च कन्या रुचिरा मत्तश्च वरवारणाः सजला क्षीरिमिच्छन्ना घटा काञ्चन राजताः पद्मोत्पलयुता भान्ति पूर्णा परमवारिणां चन्द्रांशु विकच प्रख्यम् पाण्डुरं रत्नभूषितं सज्जं तिष्ठति रामस्य बालव्यजनमुत्तमं चन्द्रमण्डलसङ्काशाम् आतपत्रं च पाण्डुरं चन्द्रमण्डलसङ्काशं मातपत्रं च पाण्डुरं सज्जं द्युतिकरं श्रीमदभिषेकतु अभिषेकपुरःसरं पाण्डुरश्च वृषः सज्जः पाण्डुराश्वश्च संस्थितः प्रसुतश्च गजः श्रीमानो औपवाह्य प्रतीक्षते अष्टौ च कन्या मांगल्या सर्वाभरणभूषिताः वादित्राणि च सर्वाणि बन्दिनश्च तथा परे इक्ष्वाकूनां यथा राज्ये सम्प्रियेथाभिषेचनं तथा जातीयमादाय राजपुत्राभिषेचनं ते राजवचना तत्र समवेता महीपतिम् अपश्यन्तो ब्रुवन् कोत्नु राज्ञो नः प्रतिवेदयेत् न पश्यामश्च राजानम् उदितश्च दिवाकरः यौवराज्याभिषेकश्च सज्जो रामस्य धीमतः इति तेषु ब्रुवाणेषु सर्वांसिद्धांश्च महीपतिं पतीन् अब्रवीथानिदं वाक्यम् सुमन्त्रो राजसत्कृतः रामं राज्ञो नियोगेन त्वरया प्रस्थितौ ह्यहं पूज्या राज्ञो भवन्तश्च रामस्य तु विशेषतः अयं पृच्छामि वचनात् सुखमायुष्यमतामहं राज्ञः सम्प्रति बुद्धस्य चानागमनकारणम् इत्युक्त्वान् अन्तःपुरद्वारम् आजगाम पुराणवित्
इत्युक्त्वान् अन्तःपुरद्वारमाजगाम पुराणवित्। तदा सक्तञ्च तद्वेश्म सुमन्त्रः प्रविवेशः, तुष्टावास्य तदा वंशं प्रविश्य स विषं विशाम्पतेः। शयनीयं नरेन्द्रस्य तदा साध्य व्यतिष्ठत, सोत्यासाद्य तु न तद्वेश्म निरस्करणिमन्तरा। आशीर्भिर् घनयुक्ताभिरभितुष्टाव राघवं, सोमसूर्यौ च काकुत्स्थ शिववैश्रवणावपि। वरुणाश्चाग्निरिन्द्रश्च विजयं प्रदिशन्तु ते। गता भगवती रात्रिरः शिवमुपस्थितं, बुद्ध्यस्वराजशार्दूल कुरु कार्यमनन्तरं। ब्राह्मणा बलमुख्याश्च नैगमाश्चागतास्त्विह, दर्शनं तेऽपि काङ्क्षन्ते प्रतिबुद्ध्यस्व राघव। स्तुवन्तं तं तदा सूतं सुमन्त्रं मन्त्रकोविदम्। प्रतिबुध्यततो राजा इदं वचनमब्रवीत्, राममानय सूतेति यदस्य विहितो मया। किमिदं कारणं येन ममाज्ञा प्रतिवाह्यते, न चैव सम्प्रसुप्तोऽहम् आनयेहाशु राघवम्। इति राजा दशरथसूतं तत्रान्वशात् पुनः। स राजवचनं श्रुत्वा शिरसा प्रतिपूज्य तं, निर्जगाम नृपावासान् मन्यमानः प्रियं महत्। प्रपन्नो राजमार्गं च पताकाध्वजशोभितम्, हृष्टप्रमुदितः सूतो जगामाशु विलोकयन्। ससूतस्तत्र शुश्राव रामादिकरणाः कथाः, अभिषेचन संयुक्ता सर्वलोकस्य हृष्टवन्। ततो ददर्श रुचिरं कैलाससदृशप्रभं, रामवेश्म सुमन्त्रस्तु शक्त्रवेश्मसमप्रभं। महाकपाटपिहितं वितर्तिशतयो शोभितं, काञ्चन प्रतिमैकाग्रं मणिविध्रुमतोरणं, शारदाभ्रदघन प्रख्यं दीप्तं मेरुगुहासमं। मणिभिर्वरमाल्यानां सुमहद्भिरलङ्कृतं, मुक्ता मणिभिराकीर्णं चन्दनाघुरुभूषितं। गन्धान मनोज्ञान् विसृजत् धार्दुरं शिखरं यथा, सारसैश्च मयूरैश्च विराजितं। सुकृतेहा मृगा कीर्णम् उत्कीर्णं भक्तिभिस्तथा, मनश्चक्षुश्च भूतानां आददतिग्म तेजसा। चन्द्रभास्कर सङ्काशं कुबेरभवनोपमं, महेन्द्रधाम प्रतिमं नानापक्षिसमाकुलं। मेरुशृङ्गसमं सूतो रामवेश्म ददर्शः, उपस्थितैः समाकीर्णं जनैरञ्जलिकारिभिः। उपादाय समाक्रान्तैस्तदा जानपदैर्जनैः, रामाभिषेकसुसुखैः उन्मुखैः समलङ्कृतं। महामेघसमप्रख्यम् उदग्रं सुविराजितं, नानारत्नसमाकीर्णं कुब्जकैरपि चावृतं। सवाजियुक्तेन रतेन सारथिः समाकुलं राजकुलं विराजयन्। वरूतिना राजगृहाभिपातिना पुरस्य सर्वस्य मनांसि हर्षयन्। ततः समासाद्य महाधनं महत्, प्रहृष्टरोमास बभूव सारथिः। मृगैः
मयूरैश्च समाकुलोल्बनं गृहं वरार्हस्य शचीपतेरिव स तत्र कैलासनिभास स्वलङ्कृता प्रविश्य कक्ष्यास्त्रिदशालयोपमाः प्रियान् वरान् राममते स्थितान् बहून् व्ययो व्यपोह्य शुद्धान् तमुपस्थितो रथी स तत्र शुश्रावच हर्षयुक्ता रामाभिषेकार्थकृता जनानां कृतां जनानां नरेन्द्रसूने सूनोरभि मङ्गलार्थाः सर्वस्य लोकस्य गिरः प्रहृष्टाः महेन्द्रसद्मप्रतिमं च वेश्म रामस्य रम्यं मृगपक्षिजुष्टं ददर्श मेरोरिव शृङ्गमुच्चं विभ्राजमानं प्रभया सुमन्त्रः उपस्थितैरञ्जलिकारिभिश्च सोपायनैर्जानपतैर्जनैश्च कोट्यापराधैश्च विमुक्तयानैः समाकुलं द्वारपदं ददर्श ततो महामेघमहीधराभं प्रभिन्नमत्पङ्गुष मत्यसह्यम् रामोपवाह्यं रुचिरं ददर्श शत्रुं जयं नाग मुद्रग्रहकायं स्वलङ्कृतान् साश्वरतान् सकुञ्जरान् अमात्यमुख्यांश्च ददर्श वल्लभान् व्यपोह्य सूतः सहितान् समन्ततः समृद्धमन्तः पुरमाविवेशः ततोद्धृक्कूटाचलमेघसन्निभं महाविमानोपमवेश्मसंयुतम् अवार्यमानः प्रविवेशसारथिः प्रभूतरत्नं सकरो यथार्णवम् इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे पञ्चदशः सर्गः।